अस्माकं विषयं देवपूजेस्य साधनेन अस्ति। कुङ्कुमं हरिद्रा पुष्पाणि समयी अक्षताः कर्पूरं जाम्बा शर्करा दक्षिणा पूजाफलिका। वयं ग्रन्थस्य महत्त्वं कथ्यते। अहं दासबोध श्री सद्गुरुचरित्र एषः भगवद्गीता एषः पुराणो रघुवंश। Today we are talking about the Hindus' holy book Bhagavad Gita. नमो नमः। अहं रवि तथा अहं खुशी। वयं नानाविध वस्त्राणां प्रदर्शनम् आयोजन। तन को ढके मन को सुहाए, तन को ढके मन को सुहाए। वस्त्र ही तो है जो जीवन को सजाए, वस्त्र ही तो है जो जीवन को सजाए। Clothes not only protect our body but also represent our culture. वयं नानाविध पक्ष्याणां वयं नानाविध पक्षिणां प्रदर्शनम् आयोजन। पक्षियों को बचाओ पर्यावरण को सजाओ, पक्षियों को बचाओ पर्यावरण को सजाओ। पक्षिणः अस्माकं पर्यावरणस्य एकं महत्त्वपूर्णम् अङ्गम् अस्ति। ते परागसञ्चारणे बीजाण्डस्य प्रसारणे साहाय्यं कुर्वन्ति तथा कीटानां नियन्त्रणं कुर्वन्ति। उदाहरणं मयूरः, काकः। Birds help in food dispersal and pollination. वयं नानाविध मत्स्यानां प्रदर्शनम् आयोजनं। मीनाः जलचक्रे महत्त्वपूर्ण अंगानि अस्तिच तेषां संरक्षण आवश्यक भवति। Fishes are very important part of our ecosystem. Naturally, they live in water. नमस्ते। मम नाम युतिका तथा मम नाम दर्शनम्। अस्माकं विषये प्राणी तथा इलेक्ट्रानिक वस्तु अस्ति। एषः व्याघ्रः, एषः सिंहः, एषः चित्रकः, एषः उष्टः, इलेक्ट्रानिक वस्तु, एषः भ्रमणध्वनि, एषः आवश्यका, एषः प्रकाशदीपः, एषः तन्त्री, एषः दूरनियन्त्रकः, एषः विद्युत् संयोजकः। They both are talking about the importance of animals in our life and electronic gadgets in our life. नमो नमः। अहं वैष्णवी तथा अहं मिताली। अद्य वयं भवद्वयः चिकित्सासामग्रीणां सङ्ख्यानां वर्णनाच विषये कथयिष्यामः। आरोग्यं परमं भाग्यं, स्वास्थ्यं सर्वसुखस्य मूलं। वैद्यः प्राणिनां बन्धुः, रक्षकः सदा। They both are talking about the medical supplies which are useful for care of life. Sanskrit is the main language of Ayurveda, and to understand the science of Sanskrit, it is necessary to know Sanskrit. And Sanskrit is also useful in mental use. एतानि संख्या अस्ति एतानि वर्णाः अस्ति 32, 39, 35। एषः हृदयश्रवणयन्त्रम्, एषः औषधानि, एषः भारमापकयन्त्रम्, एषः औषधसस्यः, एषः पत्रलिपिः। Numbers are so important in our life. Without numbers, there is no science, no maths, and no knowledge of time, and no trade. The numbers are the innermost pillar of life which subtly controls everything. नमो नमः। अहं प्रतीक्षा, अहं दीक्षा। अस्माकं विषय शाला सामग्री तथा क्रीडा सामग्री अस्ति। विद्या है सबसे बड़ी शान, बनाती जीवन को महान। विद्या प्रकाशस्य स्रोतः अस्ति। विद्या चिन्तनं पृष्ठभवति, सा आत्मविश्वासमान् च ददाति। विद्या न केवलं पुस्तकेषु अस्ति, अपि तु सा जीवनयापनस्य कला अस्ति। सा विद्याया विमुक्तये। एतानि शालाया सामग्री अस्ति। वर्णपत्रं, प्रगतिपत्रं, मापिका, निर्यासः। They are expressing the importance of education and sports. They emphasize that education is the greatest glory and the source of life, by which we can build self-respect, self-confidence, and clear thinking. खेलने कूदने का लो संकल्प, स्वस्थ रहने का यही है मंत्र। क्रीडया अस्माकं जीवने महान् महत्त्वम् अस्ति। क्रीडया शरीरकं च मानसिकं च आरोग्यं वर्धते।
नमस्ते। अहं चित्राणि अस्माकं विषयः फलानि तथा पुष्पाणि अस्ति। फलों से लदे हैं जो पेड़ कभी घमंड नहीं करते, झुके रहते हैं वो सदा कभी अकड़ नहीं करते। फलानि स्वास्थ्यवर्धकानि सन्ति, तानि विविधवटानि साधनानि च भवन्ति। Good afternoon to everyone. I am Sanjana Hemraj Patil and they both explain about the importance of the flower and fruit. So the flower are the beauty of nature and the flower are useful for making perfumes, cosmetic and also they have medicinal property. If you watch importance of the fruit, so fruit are essential for our beauty. Thank you. फूलों में छुपा है सौंदर्य का राज, हर रंग में बसी है प्रकृति की भाषा आज। नर्म पंखुड़ियाँ सिखाती हमें ममता, सुंदरता और शांति का भाव। पुष्पाणि सुगन्धितानि मनोहराणि च भवन्ति, तानि पूजायाम् अलङ्काराय च उपयुज्यन्ते। कमलं, मल्लिका, पाटलं प्रसिद्धानि पुष्पाणि सन्ति। पुष्पाणां सौन्दर्यं मनः आकर्षयति। कृषिः मूलं जगत् सर्वं, कृषकः पूजयेत् येन जीवनं स्यात् तं नमामि कृषाणः। याचा अर्थ शेती हे जगाचे मूल आहे, शेतकरी हा पूजनीय आहे, ज्याच्या कष्टामुळे आपल्याला अन्न मिळते अशा शेतकऱ्याला मी नमन करते. नमस्ते. अहं मानसी. तथा अहं तनुश्री. अद्य वयं कृषकस्य विषये जानकारीं दास्यामः. भारतदेशः कृषिप्रधानः देशः अस्ति। कृषकः राष्ट्रस्य पृष्ठधारः भवति। एतानि उपकरणानि उपयुक्तानि कुण्डालकं, हलं, परिशिलं, लवित्रं. They both are telling about the importance of farming. Farming is the most important. With the help of farming, we get fruits, flowers, fibers, etc. Thank you. कृषकस्य स्वेदः अस्ति अस्माकं पत्रे शाकानां दृश्यते। अत्र वयं शाकां विषये जानकारीं दास्यामः। शाकानि न केवल स्वादिष्टानि किन्तु जीवनाय अन्योन्यं. शाकेषु विविधानि पोषकद्रव्याणि सन्ति। नमस्ते. अहं प्रेम तथा अहं निंदिनी. अस्माकं विषय अलंकार अस्ति. अलंकार है हमारी शान, बढ़ाती स्त्रियों का सम्मान। हर कार्यक्रम में है हमारी संगी, हमारे जीवन को बनाती है रंगी, हमारे जीवन को बनाती है रंगी. अलंकार भारतीय नार्यः वास्तविकं सौन्दर्यम् अस्ति. बिन्दुमतं भारतीय संस्कृतेव महत्त्वपूर्णम् अस्ति। एषः धार्मिक, सामाजिक, सांस्कृतिक प्रतीकम् अस्ति। पादाङ्गुल्यं महत्त्वं. पादाङ्गुल्यः ऊर्जा ददाति, रक्तसञ्चारः सुधारति. नासिकाभूषणं महत्त्वं न तदारण शुभमन्यते। Imagine the world without color, without sparkle, without any personal touch. Isn't it? Thank you. We live in a world brimming with the magic of ornaments and makeup. People use them to show our style and boost our confidence. Thank you. नमो नमः। अहं कुञ्जरस्मि. तथा अहं सेजल। अद्य आवां भवदभ्यः कनधान्यनां विषये संस्कृत भाषया सूचनां दास्यामः। हर दाने में छुपा है सेहत का राज। कडधान्य करे जीवन को आवर. कडधान्यस्य लाभः. कडधान्यानि पौष्टिकानि भवन्ति. कनधान्यानि प्रतिनेः समृद्धानि भवन्ति। दालं शाकाहारिणां कृते मुख्यमन्नम्. तेषं सेवनं बलवर्धनं पाचनं च करोति। मधुमेहरोगिभ्यः एतानि हितकारिणि. कनधान्यानि स्वास्थ्याय परमं हितकराणि सन्ति। स्वास्थ्यपूर्णजीवनाय येषां सेवनम् आवश्यकम्. मुगः, चनकः, राजमाशः मुद्रिका एतानि कडधान्यानि सन्ति. बीमारी से लड़ने की शक्ति इनमें है। कडधान्य में ही तो जीवन की जरूरत है. Hello everyone, I am Aditi. They both are telling us about importance of sprouts. Sprouts are very important in our life. Sprouts keeps us healthy. They make our hair, skin good. Thank you. नमस्ते. अहं दक्षिता. तथा अहं दिव्या. अस्माकं विषये समयमत्व अनवृक्षमत्व अस्ति। एषः वटवृक्षः. एषः देवदारुवृक्षः. एषः तितानि. एषः अरिष्टवृक्षः. 12 वाजून 5 पंचाधिकद्वादशवादनं. 12 वाजून 10. दशाधिकद्वादशवादनं. Time is a precious resource because when time is gone, it cannot be recovered. So, time is very important in our life. Trees are very important for us because they give us oxygen. So, we must plant trees. Thank you. नमस्ते. अहं कृतिका. तथा अहं मैत्री. अस्माकं विषये गृहवस्तूनि अस्ति. श्रीगृहस्य च समाजस्य च आधारस्तम्भः अस्ति. सा बालकानां प्रथमशिक्षिका च कुलस्य मेरुदण्डः च भवति.
तस्य प्रेम माया सहनशीलताच इतिशा संगम वर्तते सा कुलं समाजसह सम्यक् दिशा दर्शयति जननी जन्मभूमिश्च स्वर्गादपि गर्यसि इत्यत्र अपि माता तथा च सा भार्या स्वर्गात् अपि श्रेष्ठा इति स्पष्टं भवति एषः कसुरिका एषः चमसः एषः वायुचुल्ली एषः कर्तति धन्यवादः Good afternoon. Our subject is about Good afternoon. Our subject is about household. First, we know about household. Housewife is the pillar of the society, and she is the first teacher of the child. हे बघ कोणाकडचं वर आहे